श्रीमन्नारायणीयं दशकं 19 पृतोस्तु नप्ता पृथुधर्मकर्मटः प्राचीनबर्हिर्युवतौ शतधृतौ प्रचेतसो नाम सुचेदससुतान् अजीझनत्तत्करुणाकुरानिव पितुःशुश्रूषा निरतस्य शासनात् भवत्तपस्या निरता दशापिते पयोनिधिं पश्चिम मेत्य तत्तटे सरोवरं सन्द दृशुर्मनोहरम् तदा भवतीर्थमिदं समागतो भवो भवत्सेवकदर्शनादृतः प्रकाशमासाद्य पुरः प्रचेतसात् उपादिशद्भक्तः तपस्तवस्तवम् स्तवं जपन्तस्तममी जलान्तरे भवन्तमासे विशतायुतं समाः भवत्सुखा स्वादरसादमीश्वियान् बभूव कालो ध्रुववन्न शीघ्रता तपोभिरेषा मतिमात्रवर्धिभिः सयज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारद प्रदर्शितात्मा भवतात्मतां ययौ कृपाबलेनैव पुरः प्रचेतसां प्रकाशमाघातगेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिरुदञ्चि तद्युतिः प्रचेतसां तावदयाचतामपि त्वमेव कारुण्यभराद् वरानदाः भवद्विचिन्तापि शिवाय देहिनां भवत्वसौरुद्रणुतिश्च कामदाः अवाप्य कान्तां तनयां महीरुहां तया रमध्वं दशलक्षवत्सरीं सुतोऽसु दक्षो ननु तत्क्षणाच्च मां प्रयास्यतेति न्यगदो मुदैवताम् ततश्च ते भूतलरोदिनस्तरून् कृदा दहन्तो दृहिणेन वारिताः त्रुमैश्च दत्तां तनयामवाप्यतां त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुतं कृताद्वरा प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तथावितः त्वमीशवातालयनाथ पाहि माम् श्रीहरये नमः श्री पोन्नु गुरुवायूरप्पने शरणं श्री चोट्टाणिक्करे भगवति अम्मये शरणम् आनन्द चिन्मयने शरणं नारायण अखिलगुरो भगवन्नमस्ते सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।